పట్టుకోను ఈ చోట పట్టుకో అలా చోట रामायण प्रभवादि षष्ठी संवत्सराणामध्ये अस्य यजमानस्याः जटङ्गलगोत्राद्भवस्य कोटार राघवराव नामधेयस्य अस्माकं सह कुटुम्बानां यजमानस्याः पुष्पनेलगोत्राद्भवस्य वेङ्कटरमणा नामधेयस्याः अस्माकं सह कुटुम्बानां गोत्रं पुष्पनेलगोत्राद्भवस्य राघव राघराजु वाम अस्माकं सह कुटुम्बानां क्षेमस्थैर्य धैर्य विजय भय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं पुस्तकं वाम स्वामिना वेदराय नमः ऋषिकेशाय नमः वाम प्रद्युम्नाय प्रद्धाय नमः पुरुषोत्तमाय नमः अद्वाक्षराय नमः वाम दामोदराय नमः वाम संकर्षणाय नमः वाम वासुदेवाय नमः वाम प्रद्युम्नाय वरदत्ताय नमः वाम पुरुषोत्तमाय नमः अद्वाक्षराय नमः नारसिंहाय नमः वाम जच्छताय नमः वाम धनार्धनाय नमः उपेराय नमः योगिने नमः वाम कोटि सूर्य समप्रभवे नमः वाम विरापतये नमः वाम परज्योतिषे नमः यादवेन्द्राय विदोद्वाय नमः अनंताय नमः वाम धेनुकासुरभंजनाय नमः त्रिनेत्रनावर्ताय नमः यमलाजरभंजनाय नमः मुक्तारक्ताय नमः कमलानाथाय नमः वासुदेव कामजनकाय नमः खड्गलोचनाय नमः मधुग्ने नमः मधुरानाथाय नमः द्वारकानायकाय नमः बलिने नमः वृंदावनान्त संचारणे नमः तुलसीधाम भूषणाय नमः कृष्णा हरे कृष्णा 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्णा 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 हरे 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 कृष्णा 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 हरे हरे राम विचक्रमे पृथिवी विचक्रमे सदर्च सम्मोहित्वा प्रविष्टरस्तुः तव शास्त्रवीर्यः सविरस्य नामान् इमं मे वर्णस्वदुहप मध्याटमृडया कामवसुराचके
तत्त्वायामि ब्रह्मणः वन्दमानः तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेः वार्जुरशगुं समान आयुः तमोश्रीः ओम भगवस्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं तत्तेन पुरुषं त्वम् अमृतमस्तु अमृतमस्तरणमसि ओर्जस्करं परतरगुं सोमाज्याः सप्रवारसमेतः श्री महादेवताभ्यो नमः औश्राद्धं सकलान् निवेदयामि हमारी प्यार मंजम्मा वासुजातः अस्य पूजास्तिन्द्रः नाना विजित कर्पूरವನ್ನು ఇది చదవట్టాలన్నా రమా రమా సమయానికి ఫ్యాన్ అంటే పని చేయి ఫ్యాన్ పని చేయమ్మా విద్యుత్ రావాలన్నా అక్కడే లైట్ తీసి కళ్యాణం పెడదాం అది ఏం కాదు ఆ రోజు ఈరోజు కూడా వేయచ్చు ఏం కాదు పెట్టినా రేపు మొత్తం కార్యక్రమం తొందరపాటు చేసి కొద్దిగా మకర సంక్రాంతి Nam
జనమంతా నిన్ను కొలిచి సేవిద్దునయ్యా ఇక మరు జన్మ నాకివ్వకయ్యా ఇక మరు జన్మ